नमस्कार सर्वांना, श्री स्वामी समर्थ. आपल्या या एक मराठी या चॅनलमध्ये सर्वांचे खूप खूप असे स्वागत. मित्रांनो, आज आपण स्वामी समर्थांचा जो जप ऐकणार आहोत, तो ऐकल्यानंतर आपण कोणत्याही संकटात असो तर त्या संकटाला मात करण्यासाठी आपल्याला योग्य असा किफायतशीर हा मंत्र असणार आहे. आपण हा मंत्र ऐकल्यानंतर ना आपल्याला कोणत्याही प्रकारचं संकट आलं तर त्या संकटावर मात करण्याची ताकद नक्कीच मिळणार आहे. चला तर आपण हा मंत्र ऐकूयात. आज तुमच्या समोर ब्रह्मांडातली अशी एक अद्भुत ऊर्जा प्रकट होणार आहे, जी तुमच्या नशिबाची दिशा बदलून टाकेल. होय भक्तांनो, तुम्ही अगदी अचूक ऐकले आहे की फक्त 10 मिनिटे शांत चित्तानं संपूर्ण लक्ष देऊन हा दैवी मंत्र ऐका. तुमच्या आयुष्यात आर्थिक भरभराट, यश आणि सुखसमृद्धीचा असा प्रवाह सुरू होईल, ज्याची तुम्ही कधी कल्पनाही केली नसेल. श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः. श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः. ओम नमो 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 श्री स्वामी समराय ऋणमुक्तेश्वराय नमः. ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय. श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः. श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः. ओम नमो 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 श्री स्वामी समराय ऋणमुक्तेश्वराय नमः. ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय. श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः. श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः. ओम नमो श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी स्मराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो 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 श्री स्वामी स्मराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो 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 श्री स्वामी स्मराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो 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 श्री स्वामी समराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो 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 श्री स्वामी समराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो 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 श्री स्वामी समराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो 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 श्री स्वामी समराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो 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 श्री स्वामी समराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो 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 श्री स्वामी स्मराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो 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 श्री स्वामी स्मराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो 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 श्री स्वामी स्मराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो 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 श्री स्वामी समराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो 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 श्री स्वामी समराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। श्री स्वामी समर्थाय ऋणमुक्तेश्वराय नमः। ओम नमो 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 श्री स्वामी समराय ऋणमुक्तेश्वराय नमः। ओम नमो श्री स्वामी समर्थाय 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 ऋणमुक्तेश्वराय।